श्रीगुरुभ्यो नमः हरिः ओर्च चमे सूनृता सूनृता च चमे मे पयः पयश्च चमे मे रसः रसश्च चमे मे घृतम् घृतम् च चमे मे मधु मधु च चमे मे सग्भिः सग्भिश्च चमे मे सपीतिः सपीतिश्च सपीतिरिति सा पीतिः चमे मे कृषिः कृषिश्च समे ए मे वृष्टिः वृष्टिश्च समे ए मे जैत्रम् जैत्रम् च समे ए म औद्भिद्यम् औद्भिद्यम् च औद्भिद्यमित्यौत भिद्यम् समे ए मे रयिः रयिश्च चमे ए, मे रायः रायश्च चमे ए, मे पुष्टम् पुष्टम् च चमे ए, मे पुष्टिः पुष्टिश्च चमे ए, मे विभु विभु च बिभृतिवि भो चमे मे प्रभु प्रभु च भू चमे मे बहु बहु च चमे मे भूयः भूयश्च समे मे पूर्णम् पूर्णम् च समे मे पूर्णतरम् पूर्णतरम् च पूर्णतरमिति पूर्णतरम् समे मेक्षितिः अक्षितिश्च चमे कूयवाः कूयवाश्च चमेऽन्नम् अन्नम् च समे मेक्षुत् अक्षुच्च चमे व्रीहयः व्रीहयश्च चमे मे यवाह यवा आश्च समे ऐ मे मासा आह मासा आस् समे ऐ मे तिला आह तिला आस् समे ऐ मे मुद्दाः मुद्दाश्च समे ऐ मे खल्वा आ खल्वा आश्च समे ऐ मे गोधूमाह गोधूमा आश्चमे मे मसुरा आः मसुरा आस् चमे ऐ मे प्रियङ्गवः प्रियङ्गवश्च चमे मे मेणवः अणवश्च चमे ऐ मे श्याम का आह श्याम आश्च